अथ सप्तदशोऽध्यायः। श्रीशुक उवाच। तत्र भगवतः साक्षात् यज्ञलिङ्गस्य विष्णोर्विक्रमतो वामपादाङ्गुष्ठनखनिर्भिन्नोर्ध्वाण्डकटाः विवरेणान्तः प्रविष्टाया बाह्यजलधारा तच्चरणपङ्कजावने जनारुणकिञ्जल्कोपरञ्जिताखिलजगदघमलापहोपस्पर्शनामला साक्षात् भगवत्पदीत्यनुपलक्षितवचोभिधीयमानाति महता कालेन युगसहस्रोपलक्षणेन दिवो मूर्धन्यवततार यत्तद्विष्णुपदमाहुः। यत्र हवाववीरव्रत औत्तानपादिः परमभागवतो अस्मत्कुलदेवताचरणारविन्दोदकमिति याम् अनुसवनमुत्कृष्यमाण भगवद्भक्तियोगेन दृढं क्लिद्यमानान्तर्हृदय औत्कण्ठ्यविवशा मीलितलोचनयुगलकुड्मलविगलितामलबाष्पकलयाभिव्यज्यमान रोमपुलककुलको अधुनापि परमादरेण शिरसा बिभर्ति। ततः सप्त ऋषयस्तत्प्रभावाभिघ्ना यां ननु तपस आत्यन्तिकी सिद्धिरेतावती भगवती सर्वात्मनि वासुदेवे अनुपरत भक्तियोगलाभे नैवोपेक्षितान्यार्थात्मगतयो मुक्तिमिवागतां मुमुक्षव इव स बहुमानमद्यापि जटाजूटैरुद्वहन्ति। ततोऽनेकसहस्रकोटिविमानानीकसङ्कुलदेवयानेनावतरन्तीन्दुमण्डलमावार्य ब्रह्मसदने निपतति। तत्र चतुर्धा भिद्यमाना चतुर्भिर्नामभिश्चतुर्दिशमभिस्पन्दन्ति नदनदीपतिमेवाभिनिविशति सीतालकनन्दा चक्षुर्भद्रेति। सीता तु ब्रह्मसदनात् केसराचलादिगिरिशिखरेभ्यो अधोऽधः प्रस्रवन्ती गन्धमादनमूर्धसु पतित्वा अन्तरेण भद्राश्ववर्षं प्राच्यां दिशि क्षारसमुद्रमभिप्रविशति। एवं माल्यवच्छिखरान् निष्पतन्ति ततोऽनुपरतवेगा केतुमालमभिचक्षुः प्रतीच्यां दिशि सरित्पतिं प्रविशति। भद्राचोत्तरतो मेरुशिरसो निपतिता गिरिशिखराद् गिरिशिखरम् अतिहाय शृङ्गवतः शृङ्गादवस्यन्दमाना उत्तरांस्तु कुरून् अभित उदीच्यां दिशि जलधिमभिप्रविशति। तथैवालकनन्दा दक्षिणेन ब्रह्मसदनाद् बहूनि गिरिकूटान्यतिक्रम्य हेमकूटाद्धैमकूटान्यतिरभसतररंहसा लुठयन्ती भारतमभिवर्षं दक्षिणस्यां दिशि जलधिमभिप्रविशति। यस्यां स्नानार्थं चागच्छतः पुंसः पदे पदे अश्वमेधराजसूयादीनां फलं न दुर्लभमिति। अन्ये च नदा नद्यश्च वर्षे वर्षे सन्ति बहुशो मेर्वादिगिरिदुहितरः शतशः। तत्रापि भारतमेव वर्षं कर्मक्षेत्रम् अन्यान्यष्टवर्षाणि स्वर्गिणां पुण्यशेषोपभोगस्थानानि भौमानि स्वर्गपदानि व्यपदिशन्ति। येषु पुरुषाणाम् अयुतपुरुषायुर्वर्षाणां देवकल्पानां नागायुतप्राणानां वज्रसंहनन बल वयो मोद प्रमुदित महासौरत मिथुन व्यवायापवर्ग वर्षधृतैकगर्भकलत्राणां तत्र तु त्रेतायुगसमः कालो वर्तते। यत्र देवपतयः स्वैः स्वैर्गणनायकैर्विहितमहार्हणाः सर्वर्तु कुसुमस्तबकफलकिसलयश्रिया नम्यमान विटपलता विटपिभिरुपशुम्भमान रुचिरकाननाश्रमायतनवर्षगिरिद्रोणिषु तथा चामलजलाशयेषु विकच विविध नववनरुहामोद मुदित राजहंस जलकुक्कुटकारण्डव सारस चक्रवाकादिभिर्मधुकर निकराकृतिभिरुपकूजितेषु जलक्रीडादिभिर्विचित्रविनोदैः सुललित सुरसुन्दरीणां कामकलिलविलासहासलीलावलोकाकृष्टमनोदृष्टयः स्वैरं विहरन्ति। नवस्वपि वर्षेषु भगवान् नारायणो महापुरुषः पुरुषाणां तदनुग्रहाय आत्मतत्त्वव्यूहेनात्मना अद्यापि सन्निधीयते। इलावृते तु भगवान् भव एक एव पुमान् न ह्यन्यस्तत्रापरो निर्विशति भवान्याः शापनिमित्तग्नो यत् प्रवेक्ष्यतः स्त्रीभावस्तत्पश्चाद् वक्ष्यामि। भवानीनाथैः स्त्रीगणार्बुदसहस्रैरवरुध्यमानो भगवतश्चतुर्मूर्तेर्महापुरुषस्य तुरीयां तामसीं मूर्तिं प्रकृतिमात्मनः सङ्कर्षणसंज्ञाम् आत्मसमाधिरूपेण सन्निधाप्यैतदभिगृह्णन् भव उपधावति। श्रीभगवानुवाच। ॐ नमो भगवते महापुरुषाय सर्वगुणसङ्ख्यानायानन्ताय व्यक्ताय नम इति। भजे भजन्यारणपादपङ्कजं भगस्य कृत्स्नस्य परम्परायणम् भक्तेष्वलं भावितभूतभावनं भवापहं त्वा भवभावमीश्वरम् न यस्य मायागुणचित्तवृत्तिभिर्निरीक्षतो ह्यण्वपि दृष्टिरज्यते ईशे यथा नोजितमन्युरंहसां कस्तं न मन्येत जिगीषुरात्मनः असदृशो यः प्रतिभाति मायया क्षीबेव मध्वासवताम्रलोचनः
ननागवध्वोर्हण ईशिरे ह्रिया यत्पादयोः स्पर्शनदर्शितेन्द्रियाः यमाहुरस्य स्थितिजन्मसंयमं त्रिभिर्विहीनं यमनन्तमृषयः न वेदसिद्धार्थमिव क्वचित् स्थितं भूमण्डलं मूर्धसहस्रधामसु यस्याद्य आसीद्गुणविग्रहो महान् विज्ञानधिष्ण्यो भगवानजः किल यत्सम्भवोऽहं त्रिवृता स्वतेजसा वैकारिकं तामसमैन्द्रियं सृजे एते वयं यस्य वशे महात्मनः स्थिताः शकुन्ता इव सूत्रयन्त्रिताः महानहं वैकृततामसेन्द्रियाः सृजाम सर्वे यदनुग्रहादिदम् यन्निर्मितां कर्ह्यपि कर्मपर्वणिं मायां जनोऽयं गुणसर्गमोहितः न वेदनिस्तारणयोगमञ्जसा तस्मै नमस्ते विलयोदयात्मने इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे 17 अध्यायः।